श्रीमद्वाल्मीकि रामायणं किष्किन्धाकाण्डं त्रयोदशः सर्गः। वालिनं जिगांसु रामः सुग्रीवादिभिः सह किष्किन्धां प्रस्थितो मध्ये मार्गं दृष्ट रमणीय वनखण्डः कस्येदमाश्रमम् अस्थानम् इति सुग्रीवं पप्रच्छ। सशरीरं दिवं गतानां सप्तजननामर्षीणां तपः प्रभावं समन्य तेषामिदम् आश्रमस्थानम् इत्युपसंहरन् सुग्रीवः कल्याणकामैः एव अवश्य प्रणम्यानेतान् प्रणमेति रामं प्रवर्तयति। तथा रामस्तान् प्रणम्य सर्वैः समं किष्किन्धां जगाम। ऋष्यमु काच धर्मात्मा किष्किन्धां लक्ष्मणाग्रजः जगाम सह सुग्रीवो वालिविक्रमपालितां समुद्यम्य महच्छापं रामकाञ्चनभूषितं शरांचादित्यसङ्काशान् गृहीत्वा रणसाधकान् अग्रतस्तु ययौ तस्य राघवस्य महात्मनः सुग्रीवसंहतग्रीवो लक्ष्मणस्य महाबलः पृष्ठतो हनुमान् वीरो नलो नीलस्य वीरवान् तारश्चैव महातेज हरियूतपयूतपः देवी क्षमाना वृक्षांश पुष्पभारवलम्बिनः प्रसन्नाम्बुवहाश्चैव सरितसागर सागरं गमाः कन्दराणि च शैलांश निर्धराणि महास्तदा तथा गुहास्तथा शिखराणि च मुख्यानि दरीश्य प्रियदर्शनाः वैदूर्य विमलैस्तोयैः पद्मैश्चाकोशकुण्डलैः कुड्मलैः शोभितान् सजलान् मार्गे तटाकांश्चावलोकयन् कारण्डैसारसैर्वञ्चुलैर्जलकुट्कुटैः चक्रवाकैस्तथा चान्यैः शकुनैः प्रतिनादितान् मृदुषष्पाङ्गुराहारान् निर्भयान् वनचारिणां चरतां सर्वतः पश्यन् स्थलीषु हरिणा स्थितान् तटाकवैरिणश्चापि शुक्लदन्तमिभूषितान् घोरानेकचरान् वन्यान् द्विरिदान् कूलघातिनः मत्ताग्निरितटोक्लुष्टान् पर्वतानिव जङ्गमान् वानरान् द्विरद प्रख्यान् महीरेणु समुक्षितान् वने वनचरान् शान्यान् केचराश्च विहङ्गतान् विहङ्गमान् पश्यन्त स्ववरिता जग्मुः सुग्रीववशवर्तिनः तेषां तु गच्छतां तत्र त्वरितं रघुनन्दनः द्रुमषण्डवनं दृष्ट्वा रामसुग्रीवमब्रवीत् एष मेघ इवाकाशे वृक्षषण्डः प्रकाशते मेघसङ्गातविपुलं पर्यन्तकदलीवृतम् किमेतद् ज्ञातुमिच्छामि सखे कौतूहलं मम कौतूहलापनयनं कर्तुमिच्छाम्यहं त्वया तस्य तद्वचनं श्रुत्वा राघवस्य महात्मनः गच्छन्नेवाच चक्षेत सुग्रीवस्तन्महद्वनम् एतद् राघव विस्तीर्णमाश्रमं श्रमनाशनम् उद्यानवनसम्पन्नम् स्वादुमूलफलोदकम् अत्र सप्तजना नाम मुनयः शंसितव्रताः सप्तैवासन्नदर्शीषा नियतं जलशायिनः सप्तराष्ट्रे कृताहारा वायुनाचलवासिनः दिवं वर्षशतैर्याताः सप्ताभिः सकले वराः तेषामेतत् प्रभावेन द्रुमपाकार संवृतम् आश्रमं सुदुरादर्शमिति सेन्द्रैः असुरासुरैः
पक्षिणो वर्जयन्त्येतत्तस्तात्तान्ये वनचारिणः विशन्ति मोहाद्ये अप्यत्र न निवर्तन्ति ते पुनः विभूषणरवाश्चात्र श्रूयन्ते सकलाक्षराः तूर्यगीतस्वनश्चापि गन्धो दिव्यश्च राघव त्रेतायोऽपि दीप्यन्ते धूमो ह्येष प्रदर्श्यते वेष्टयन्निव वृक्षाग्रान् कपोताङ्गारुणे गारुणोद्गणः एते वृक्षा प्रकाशन्ते धूमसंसक्तमस्तकाः मेघजालप्रतिच्छिन्ना वैदूर्यगिरयो यथा कुरु प्रणामं धर्मात्मं स्थेषाम् उद्दिश्य राघव लक्ष्मणेन सह भ्रात्रा प्रयतः संहताञ्जलिः प्रणमन्ति हि ये तेषां ऋषीणां भावितान् मनां न तेषाम् अशुभं किञ्चित् शरीरे राम विद्यते ततो रामः सह भ्रात्रा लक्ष्मणेन कृताञ्जलिः समुद्दिश्य महात्मानस्तान् ऋषीन् नाभ्यवादयत् अभिवाद्य च धर्मात्मा रामो भ्रात्रा च लक्ष्मणः सुग्रीवो वानराश्चैव जग्मु संहृष्टमानसाः ते गत्वा दूरमध्वानं तस्मात् सप्तजनाश्रमात् तदृशुस्तां दुरादर्शां किष्किन्धां वालिपालितां ततस्तु रामानुज रामवानराः प्रगृह्य शास्त्रान्युदितोऽग्रजयतजः अग्रतेजसः पुरीं सुरेशात्मजवीर्यपालितां वदाय शत्रो पुनरागतास्मिहतास्त्विह इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे त्रयोदशः सर्गः।